हृदि विचन्दये त्वामहं नटेशसुरपूजितं तव तु कुञ्चितं ह्रीजनाः विचिन्त्य सकलेक्षितं समुपयन्ति भक्तानकिं कथं नु विषयोन्मुखः शिवकपर्दिनं सन्ततं चिदम्बरमहानटं हृदि विचिन्तये त्वामहं सदा शिवभवं स्मृतः क्षणिकतोऽपि सर्वात्मिह विनाशमयदेशकालः भाग्यहीनस्त्वयं त्वदीयपरिचिन्तन रहितनष्टजन्मा सदा चिदम्बरमहानटं हृदि विचिन्तये त्वामहं त्वमेव जनको मम त्वमसि मे प्रसूयक्षितं समुपयन्ति भक्तानकिं कथं नु विषयोन्मुखः शिवकपर्दिनं सन्ततं चिदम्बरमहानटं हृदि विचिन्तये त्वामहं सदा शिवभवं स्मृतः क्षणिकतोऽपि सर्वात्मिह विनाशमयदेशकालः भाग्यहीनस्त्वयं त्वदीयपरिचिन्तन रहितनष्टजन्मा करुणामूर्तिं प्रक्षितं शङ्करं करुणामूर्तिं प्रणम्य परयामुदा विनयानता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तश्रुतं महादेव परयामुदा त्वत्तश्रुतं महादेव सर्वं नाम सहस्रकं नटेशस्य तु नामानि नश्रितानि मया प्रभो मेलनं ध्यायेदात्मविमोहसंस्थितपदं वक्तां सुतं शङ्करं किञ्चित् कुञ्चितवामपादमतुलं व्यालं बबाहं तुभिः त्वामेकोन्द्रधनुश्च पाशदहनो दक्षे करैश्चाभयं पौष्पं मार्गणं कुशं धमरुकं बिभ्राणमच्छच्छविं लम्बृथिव्यात्मने गन्धं कल्पयामि अम्माकाशात्मने पुष्पं कल्पयामि यं विष्णुमाशं पतिः विद्यालक्ष्याभक्तरः वरदो वरमनोमन्यो वरिष्ठो विद्यलमहृते वेदवेद्यो वेदरूपो वेदवेदान्तवित्तमः वेदार्थब्रह्मज्ञो ब्रह्मचेतनः गायको गुरुडारूढो गजाशिवमर्दनः गर्वितो गगनावासो ग्रन्थित्रलेभेदनः भूतमुक्तारयजन्तु भूतमोगो भुजङ्गभृते अतस्तस्तु करस्तारस्तस्तामास्तस्य सदाशिवः शक्तिपातकरश्चक्रश्शाश्वतश्रेयसान्निधिः अजीर्णस्तु कुमारोऽन्यः पारदर्शी पुरन्दरः अनावरणविज्ञानो निर्विभागो विभावसुः विज्ञानमात्रो विरजातिरामो विविधाश्रयः वास्तैश्च गृहस्थैश्च सर्वैर्यक्षं प्रयत्नतः नित्यकर्मवदेवेदं स्तोत्रं यक्षं सदा ददामि ब्रह्मादयोऽपि यन्नामपाठस्यैव प्रसादकः सृष्टिस्थित्यन्तकर्तारो जगतां चिरजीविनः यदिदं नयस्कर्वे हयग्रीवादयः पुरा पठित्वा परमां सिद्धिं पुनरावृत्तिवर्जितां प्रापिते तदिदं स्तोत्रं पठत्वमपि शैलजे अस्मात् परमं वेद्यं नास्ति सत्यं मयोदितम् ॐ नित्याकाशभेदकल्पे प्रत्यक्षसिद्धिप्रदे उमामहेश्वरसंवादे पञ्चविंशतिमूर्तिप्रकरणे